ऊर्ध्वा उदयेत् पुरुखाः पादोऽस्येहा भवत्पुनः ततो विख्वं व्यक्रामत्सा शरणानशने अभि भगवते अम्बिकेश्वराय नमः। अर्घ्यं समर्पयामि आचमनीयम् ॐ ततो विराड जायत विराजो अधिपुरुषः सदा तो अत्यरिच्यत पश्चात् भूमिमथो पुरः। अम्बिकेश्वराय नमः। आचमनीयं समर्पयामि स्नानम् तस्माद्यज्ञाः सर्वभूताः संहृतं प्रेखदाज्यम् पशुस्तांशकरे वायव्या नारण्याग्राम्याश्च ये पयस्नानम् ॐ पयाः पृथिव्यां पय ओखधि भूपयो दिव्यान्तरिक्षे पयोधाः पयसवतीः प्रदेशाः सन्तु मह्यम् कामधेनुसमुत्पन्नं सर्वेषां जीवनं परं पावनं यज्ञहेतुश्च स्नानार्थं अंबिकेश्वर महादेवाय नमः। वैष्णायं नमः समर्पयामि दधिस्नायं नमः। ॐ दधिक्रावणो अकारिखं जिष्णो रश्वस्य वाजिनाः सुरभिनो मुखाकरत्प्रण आयुग्गो खेतारिखत। ॐ आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे। शुद्धोदकस्नानं समर्पयामि कृतस्नानम् ॐ घृतं मिमिक्षे घृतमस्य जो निर्घृते शीतो घृतमस्य धाम आनुकुवधमावदायसु वसुवाः कृतं रेखभुवक्षि हव्यम् नवनीतसमुत्पन्नं सुस्वादुमधुरं मधु तेजपुष्टिकरं दिव्यं स्नानार्थं प्रतिगृह्यताम्। शुद्धोदकस्नानम् यो वाहा शिवतमो रसस्तस्य भाजयते हनः उषतीरिव मातरः। मधुस्नानम् ॐ मधुवातायते माधुक्षरन्ति सिन्धवा माध्वीर्नाः सन्तोषधेः मधुनक्तमुतो खसो मधुमत्पार्थिवक्कु रजाः मधुर्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमा अस्तु सूर्या माध्वीर्गावो भवन्तु नः। शुद्धोदकस्नानम् तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथ आपो जनयथा च ॐ अपागुरसमुद्भय सगुं
उत्तममुपयामगृहीतोऽसीन्द्राय तवा जुष्टं गृह्णाम्येकते ज्योतिरिन्द्राय तवा जुष्टतमम् ॐ पुनन्तु मा देवजनाः पुनन्तु मनसा धियाः पुनन्तु विश्वा भूतानि जातवेदाः पुनीमा ॐ पञ्चनद्याः सरस्वती मापेयन्ति ससरोदसा सरस्वती तु पञ्चधासो देशे भवत्सरिता पयोदधिकृतं चैव मधु च शर्करायुतं पञ्चामृतं मया नीतं स्नानार्थं प्रतिगृह्यताम् पञ्चामृतस्नानान्ते शुद्धोदकस्नानम् गन्धोदकस्नानम् ॐ गन्धर्वस्वाविश्वावसु परिदधातु विश्वस्यार्ष्यै यजमानस्य परिधीरस्य अग्नि चलो जल चढ़ा मैं हाथ धो पीछे इनका हाथ धुला ही पीछे पिला